श्री गुरुभ्यो नमः। मंत्रार्थ चिंतन वर्गार्थम समेषां स्वागतम्। अयं द्वितीयः वर्गः। शांति मंत्रेण आरम्भं कुर्मः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शांति शांति शांति। गतपर्याये प्रथमकक्षायां वेदस्य विषये तथा च वेदमन्त्रार्थस्य चिन्तनं किमर्थं करणीयं, तत् किं प्रयोजनम् इत्यादि वयं चिन्तितवन्तः। अर्थज्ञानपुरस्सरं पठनमेव वेद आत्मसात्करणमेव अत्यधिकफलदायी इति स्वयं वेदांगभूत निरुक्तस्य वचनं वयं श्रुतवन्तः। अतः अन्यत् वेदार्थस्य वेदः अखिलः धर्ममूलम् इति अस्माकं समग्रस्य धर्मस्य तदेव मूलम्। अतः मूलगतः कः अर्थः अस्ति सः अस्माभिः अवश्यमेव अवगन्तव्यः। वेदाधारितानि अन्यानि शास्त्राणि, वेदरक्षणार्थानि अन्यानि शास्त्राणि, वेदांगशब्दितानि शास्त्राणि यानि सन्ति तानि सर्वाण्यपि वेदस्य रक्षणार्थम् आगतानि। तर्हि वयं कस्य रक्षणं कुर्वन्तः स्मः इति अस्माभिः ज्ञातव्यं खलु। तस्मिन् किम् अस्ति इत्यपि अस्माभिः ज्ञातव्यम्। अतः वेदार्थस्य अवबोधनार्थं प्रयत्नः करणीयः। नाम बहवः अर्थाः भवन्ति, यतोहि वेदाः नाम अस्माभिः सर्वैः अपि अर्थं बुद्ध्वा शब्दरचना क्रियते। तन्नाम एकम् अर्थम् अहं चिन्तयामि, मया एतद् वक्तव्यम् इति मनसि पर्यालोच्य तदनन्तरम् अहं वाचा प्रकटयामि। परन्तु ऋषयः अस्माकं सम्प्रदाये अस्ति, ऋषयः मन्त्रद्रष्टारः, तेषां तु अत्युन्नत मनस्समाधानं यदा भवति ततः स्वयं वाचः निर्गच्छन्ति। अतः तदनन्तरं लौकिकानां हि साधूनाम् अर्थं वाग् अनुवर्तते, ऋषीणां पुनराद्यानां वाचम् अर्थः अनुधावति। यथा अस्मिन्नपि श्लोके, प्रसिद्धे श्लोके उक्तं, ये उत्तमजनाः भवन्ति, लोके लोकव्यवहारनिष्ठाः भवन्ति, तेषां सर्वेषामपि ते अर्थचिन्तनं कुर्वन्ति। तदनन्तरं ते विचिन्त्य शब्दानां प्रयोगं कुर्वन्ति। ऋषीणां पुनराद्यानां, ये तावद् ऋषयः आद्याः श्रेष्ठाः भवन्ति, ते ते यद् उच्चारयन्ति तेषाम् अनुभवेन तेषां ज्ञानस्थित्या झटिति पदानि निर्गच्छन्ति। वाचं अर्थः अनुधावति, तेषां वाचं अर्थः अनुवर्तते। तत्र वयम् अर्थान् योजयामः। ओ एवम् अर्थः स्यात्, एवम् अर्थः स्यात्, तस्य महात्मनः अनुभवात् इदम् उदीरितं, तस्मात् एषः अर्थः स्यात् इति नानास्तर लोके अपि ये अनुभविनः भवन्ति तेषां वाचः कः अर्थः इति वयं पश्यामः। परन्तु विशेषेण ऋषयः मन्त्रद्रष्टारः, तेषां वाक्यं प्रथमम् आगच्छति, तदनन्तरं तस्य नाना अर्थाः अस्माभिः तत्र अवगन्तुं प्रयत्यते। तत्र अतः मन्त्रार्थः इति यदा उच्यते सुलभः न, अयमेव अर्थः इत्यपि न। तद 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 डिस्क्लेमर रूपेण वक्तुम् एतत् सर्वं मया एतत् आरचितमस्ति। ओ
मया यदुच्यते स एव मन्त्रार्थः, तद्भिन्नः मन्त्रार्थः एव नास्ति इति न। तत्र अस्माकं वेदाङ्गानां तत्र शिक्षा, व्याकरणं, छन्दः, निरुक्तं, ज्योतिषं, कल्पः इति यानि वेदाङ्गानि सन्ति तेषां तत्र फ्रेम्वर्क् इति यदुच्यते तत् परिपालयन्तः अपि वेदानां नाना अर्थाः प्रकटयितुं शक्याः। अहं यथा बुद्धि केचन इदानीं यथा यथा प्रतिभानं तथा विवरणं कुर्वन्ति किल, तद्विषये अहं न वदामि। फालोयिंग द फ्रेमवर्क ऑफ द शास्त्रास् इट्सेल्फ, तत्र वेदानां नाना अर्थाः तत्र कल्पयितुं शक्याः। वेदे अपि उच्यते, तम शास्त्रेषु वेदव्याख्यातारः अपि वदन्ति आधिभौतिक आधिदैविक आध्यात्मिकाः अर्थाः एकस्यैव मन्त्रस्य भवन्ति। अग्रे यदा वयं गायत्री मन्त्रं तस्य विवरणं पश्यामः, तत्र एकस्यैव मन्त्रस्य शास्त्रीय शैल्या एव बहवः अर्थाः कथं भवन्ति इति वयम् अग्रे पश्यामः। अतः विवक्षितम् एतदेव यत् वेदानां प्रामाणिक अर्थविवरण प्रयत्नः यदा क्रियते तदापि नाना अर्थाः भवन्ति। शास्त्र पृष्ठभूमिं परिपालयन्तः अर्थविवरणं यदा कुर्मः तदा एव नाना अर्थाः सिद्ध्यन्ति। तस्मात् परन्तु एकः प्रामाणिकः भाष्यगतः सायणाचार्याः अस्माकं सर्वेषामपि आदरणीयाः। 14 शतमाने ते आसन् विजयनगर पार्थिवाः राजानः, विजयनगरस्य राजानः तान् परिपालितवन्तः, पोषितवन्तः। तदा तैः सर्वेषां वेदभागानां भाष्यं रचितं, शास्त्रपृष्ठभूमौ एव तैः रचितम्। अतः तदाधारेण अर्थः विव्रियते। अनन्तरं तत्र अनेके अर्थाः अस्माभिः चिन्तयितुं शक्याः। परन्तु अयं प्राथमिकः अर्थः अस्माभिः संस्कृतज्ञैः अवश्यमेव ज्ञातव्यः। अयम् अन्यथा इदं मदीयम् इति भावना न उदेति। यावत्पर्यन्तं नाम वयं कदाचित् पश्यामः भारते अपि बहु दूरात् जनाः आगत्य वयं यत्र कुत्रचित् प्रदेशे निवसामः, मन्दिरं भवति अथवा प्राचीनशिल्पं भवति, प्रतिदिनम् अस्ति, तत् पश्यामः, तत्र अस्ति, तावदेव। अस्माकं तद्विषये महान् आदरः कोऽपि न भवति। परन्तु बहु दूरात् कश्चन आगत्य ओ एतद् अत्यद्भुतम् अस्ति भो, भवान् न जानाति वा, अत्र अस्ति पश्यतु, अत्र एतस्य शिल्पस्य वैशिष्ट्यं कथमस्ति पश्यतु। यदा तत्रत्य इंट्रिकेसीस् सूक्ष्मताः सः वदति, ओ एतद् अस्माकं समीपे अस्ति इति न बुद्धवन्तः, न अवगतवन्तः एव खलु इति तथा भावना अस्माकम्। एवमेव वेदसाहित्यं प्रतिदिनम् अत्र शृणुमः, प्रतिमार्गं श्रूयते। अत्र कदाचित् विवाहः भवति, कुत्रचित् मन्दिरे वेदशब्दः श्रूयते, भवति अत्र एतत् सर्वं रिचुवल् इति आङ्ग्लपदेन वयं डिस्मिस् कुर्मः। परन्तु तत्र यन्निहितम् अस्ति तस्य प्राथमिकः वा परिचयः यदि प्राप्यते तर्हि कीदृशं ज्ञानम् अस्ति अस्माकं समीपे इति कश्चन परिचयः भवति। एतत् उद्देश्येनैव अस्य तदा तस्य रक्षणे, तस्य रक्षणं सार्थकं भवति। यत् तस्य मूल्यम् अवगच्छामः, हो तदा अवश्यमेव इदं रक्षणीयम् इति भावना सार्थिका भवति। तस्मात् अयं मन्त्रार्थप्रयत्नः इति पुनरपि एकवारं पृष्ठभूमिं स्पष्टीकृतवान्। इदानीं यथा वितौट् मच् अडो इति वदन्ति, पुनः साक्षात् मन्त्रार्थमेव वयं प्रविशामः। गतपर्याये मया उक्तं वयं शन्नो मित्रः शं वरुणः इति मन्त्रस्य चिन्तनं अस्माभिः कर्तुं शक्यते इति अस्माभिः चिन्तितम् आसीत्। तस्यैव अनुवर्तनं वयं कुर्मः। यथा मया उक्तं, किमर्थम् अयमेव मन्त्रः स्वीक्रियते इति चेत् मम स्वशाखा तत्र तैत्तिरीय शाखा भवति यजुर्वेदस्य। यजुर्वेदस्यापि कृष्णयजुर्वेदः, शुक्लयजुर्वेदः इति भेदः भवति। तद्विवरणं सर्वम् अग्रे पश्यामः क्रमेण। तत्र तैत्तिरीय तत्र उपनिषदः अपि भवन्ति, संहिता, ब्राह्मणम्, आरण्यकम्, उपनिषदः इति वेदानां प्रभेदाः। अत्यन्तं विशालं साहित्यं।
न बह्व्यः उच्छिन्नशाखाः शाखाः उच्छिन्नाः बहवः बहुसङ्ख्याकाः वेदशाखाः नष्टाः चेदपि यावत्यः सन्ति यावत्यः उपलभ्यन्ते यावत्यः प्रचारे सन्ति यावतीनां वेदशाखानाम् उच्चारणमस्ति तदपि विशालमेव अस्ति इदानीमपि वयं ज्ञानसम्पन्नाः एव बहु नष्टं चेदपि इदानीं बहु अस्ति अतः तादृश उपनिषद् एका तत्र तैत्तिरीय उपनिषद् इति तत्र तैत्तिरीय उपनिषदः शिक्षावल्ली इति प्रथमा उपनिषत् तस्य शान्तिमन्त्रत्वेन एषः शन्नो मित्रशं वरुणः इति मन्त्रः भवति। अहम् एकवारम् उच्चारयामि, कृपया शृण्वन्तु। मन्त्रोच्चारणं न पाठ्यते, तथा यथा मया उक्तं तत् भवन्तः स्वस्व तत्र निकटवर्तिनां तत्र गुरूणां समीपे कृपया मन्त्रोच्चारणं पठन्तु। अत्र अर्थविवरणे अस्माकं तात्पर्यम्। शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। अयं मन्त्रः। अस्यापि मन्त्रस्य वयं द्रष्टुं शक्नुमः द्वौ भागौ, वस्तुतः त्रयः भागाः। अयम् एकः भागः, शन्नो विष्णुरुरुक्रमः इति पर्यन्तम् एकः भागः। अवतु वक्तारम् इति द्वितीयः भागः। ओम शान्ति शान्ति शान्तिः इति तृतीयः भागः। ओम शान्ति शान्ति शान्तिः इत्यपि वैदिकः मन्त्रः। तस्यापि तत्र वेदभाष्यकारैः अर्थः दत्तः अस्ति। अतः अस्य मन्त्रस्य त्रयः भागाः भवन्ति। एतेषां त्रयाणां भागानां तत्र भाष्या पुरस्सरं सरलमेव भवति भाष्यं। वाक्यानि अपि अत्यन्तं सरलानि अवगन्तुं ललितानि एव तत्र वाक्यानि। भाष्यं प्रसन्नगम्भीरम् इति शङ्कराचार्याणां भाष्यविषये उच्यते। तत् प्रसन्नमपि भवति गम्भीरमपि भवति। प्रसन्नं मीन्स् ल्यूसिड्, गम्भीरं मीन्स् deep. Nama, it has very great layers of meaning, and it's very significant as to why those words were used by the commentator. Ataha prasannam gambhiram bhashyam iti तत्र शाङ्करभाष्यस्य विषये वाचस्पतिमिश्राः आचार्याः कथयन्ति। तादृशमेव इदं सायणभाष्यमपि दृश्यते मम। तस्मात् तादृशं सरलमेव भाष्यं। वयं संस्कृतभाषा सरला इति वदामः, भाष्यवाक्यान्यपि सरलान्येव। तेषां श्रवणसंस्कारः अपि अस्माभिः प्राप्तव्यः। अतः तत् पुरस्सरं तत् पुनः मया भाष्यवचनमपि किमर्थम् उच्यते इति चेत् एते अर्थाः मम कपोलकल्पिताः न सन्ति। परम्परागताः एव एते अर्थाः इति ज्ञापयितुमपि भाष्यवचन उल्लेखपुरस्सरं मया तत्र विवरणं यथामति क्रियते। अतः वयं तत् पश्यामः। हा, तत्र आदौ तत्र वदति सर्वदापि किमपि न प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते इति एकं वाक्यम्। एषः मन्त्रः किमर्थं मया उच्चारणीयः इति यदा मनसि प्रश्नः उद्भवति तदा स्वयम् आचार्याः वदन्ति योगान्तरायाणाम् उपशमनाय जप्यं मन्त्रमाह। योग अंतरायाः भवन्ति, योग अंतरायाणाम् उपशमनाय मन्त्रमाह जप्यं मन्त्रमाह। प्रयोजनं किं? शन्नो मित्रशं वरुणः इति मन्त्रस्य प्रयोजनं किं? योग अंतरायाणाम् उपशमनम्। योगस्य योगानुष्ठानस्य ये अंतरायाः, विघ्नः, अंतरायः, प्रत्यूहः, एतत् सर्वं समान अर्थकं भवति। नाम हिंड्रेन्सेस्। योग मार्गे ये अंतरायाः भवन्ति तेषाम् उपशमनाय, तेषां विनाशनाय
कः यः मन्त्रः जपनीयः तस्य मन्त्रस्य इदानीं तस्य कथनं पूर्वं मया कृतं। शन्नो मित्रशं तर्हि अन्तराय नाशनाय कस्य अन्तरायः योगस्य योगशब्दो न योगशब्दस्य कः अर्थः योगशब्दाभिधेयस्य चित्तैकाग्र्य हेतोः उपासनस्य योगशब्दाभिधेयस्य योग योगो नाम कः इति चेत् चित्तैकाग्र्यार्थं यद् उपासनं सः योगः चित्त एकाग्रता प्राप्त्यर्थं यद् उपासनं शास्त्रे उच्यते सः योगशब्दवाच्यः भवति चित्त ऐकाग्र्यं नाम किम् इति चेत् चित्तं सामान्यतः विचलितं भवति अस्माकं बुद्धिः किं भवति एतत् कुर्मः वा तत् कुर्मः वा तत्र गच्छामः वा एतत् अत्र गच्छामः तत् कुर्मः यदा एकं कार्यं हस्ते स्वीकुर्मः तदा बहूनि अन्यानि कार्याणि मनसि स्फुरन्ति एतत् किञ्चित् कृत्वा आगत्य पुनः अनुवर्तयामि पुनः तत् समाप्य आगच्छामि इत्यादि किं भवति इति चेत् मनः विचलितं भवति न केवलम् अधुनातनं कार्यं प्राचीनमपि कदाचित् चिन्तनम् आगच्छति ओ तस्मिन् दिने तेन एवम् उक्तं तया एवम् उक्तं सः भावः एषः भावः इति our mind has enough distractions तत्रापि क्षिप्तं मूढं विक्षिप्तम् इत्यादि मनसः स्थितिः भवति क्षिप्तं नाम वेरी वेरी रेस्टलेस तादृशं चित्तं वेरी रेस्टलेस इति उच्यते क्षिप्तं विषयेषु क्षिप्तं भवति तत्र गच्छामि अत्र गच्छामि इत्यादि क्षिप्तं मूढं नाम किम् इति चेत् अत्यन्तं तत् तमो भरितं यद् भवति न किमपि न करोमि किमपि न स्फुरति as if the mind is numbed तादृश भावः कार्ये तत्र कार्ये एव प्रवृत्तिः न भवति चित्तस्य भारः भवति किमपि न चिन्त्यते अस्माभिः चिन्तनीयं करणीयं किञ्चित् परन्तु किमपि न स्फुरति अथवा किमपि कर्तुं मनः नास्ति तादृशं तत्र मूढम् इति उच्यते यथा महिषः जले एवमेव निमग्नः भवति नाम तस्य आवश्यकता अस्ति शरीरे तत्र शान्तिः भवेदिति परन्तु अस्माकं बुद्धिः कदाचित् एवमेव एकत्र तिष्ठति किमपि न करोति अतः तद् मूढम् इत्युच्यते विक्षिप्तम् इति चेत् विचलितं मनः किन्तु एकं विषयं किञ्चित् आधिक्येन तत् करोति सामान्यतः अस्माकं जीवने वयं यद्यत् कुर्मः विक्षिप्त स्थितौ कुर्मः amidst distraction we can focus a bit also so तादृश स्थितिः विक्षिप्त स्थितिः अनन्तरम् अग्रिम स्थिति द्वयं तत् योगशास्त्रीयं अभ्यासेन प्राप्यं तत् एकाग्र स्थितिः निरुद्ध स्थितिः इति एकाग्र स्थितिः नाम एकः एव विषयः गृह्यते तस्मिन्नेव मनः गच्छति यत् किमपि यथा बुद्ध भगवान् उक्तवान् पूर्वम् इहासने शुष्यतु मे शरीरं त्वगस्थि मांसं विलयं प्रयातु अप्राप्य अप्राप्य बोधिं बहुजन्म दुर्लभां नैवासनात् कायमतश्चलिष्ये इति बुद्ध भगवान् पूर्वं तत्र उक्तवान् कस्मिंश्चित् श्लोके अयं प्रसिद्धः बुद्धचरिते स्यात् अश्वघोषस्य अस्मिन्नेव शरीरे नाम बोधिवृक्षस्य अधः यदा उपविष्टः तदा अस्मिन्नेव आसने मम शरीरं शुष्कं भवतु त्वक् अस्थि मांसं विलयं प्रयातु एतत् सर्वम् अस्माकं शरीरं यदस्ति तस्य त्वक् चर्म अस्थि बोन्स् मांसं यत् मसल्स् पोर्शन्स् सर्वमपि विनष्टं भवतु अप्राप्य बोधिं बहुजन्म दुर्लभां without attaining that enlightenment which is hard to come by in so many births naivasanat kayam ataschalishye I will not move my body from this seat iti etat this is one classical example for ekagrata anyat kimapi na kriyate yat karyam grihyate tadeva kriyate tat चित्तस्य एकाग्रता इति उच्यते अनन्तरं निरुद्ध स्थितिः इति अस्ति सा अग्रे यौगिक स्थितिः तत्र अहं करोमि इदं कार्यम् इत्यादि अपि बोधः न भवति तत्रैव तन्मयता पूर्णतया स्वस्यैव विस्मृतिः
अहम् इदानीं फोकस् कुर्वन् अस्मि इति बोधः यदा अस्ति तद् ऐकाग्र्यम् सः बोधः अपि नष्टः नाम अहं पूर्णतया तस्मिन् यदा अहं कृष्णं ध्यायामि अहं कृष्णं ध्यायन् अस्मि इति अवेर्नेस् यदि अस्ति तत् नाम अहमस्मि ध्याता इदं कृष्णस्य स्वरूपं मम चित्तम् इदानीं तस्य ध्याने निमग्नम् इत्यादि तत्र त्रिपुटी ज्ञानं यदा अस्ति द मेडिटेटर ऑब्जेक्ट ऑफ मेडिटेशन द एक्ट ऑफ मेडिटेशन एतत् त्रयस्य विषये यदा बोधः अस्ति तदा एकाग्रता इति उच्यते अथवा ध्यानम् इति उच्यते ध्याने वयम् एकाग्रतामेव प्राप्तुं प्रयत्नं कुर्मः परन्तु केवलं मम मनः एव कृष्णः यदा अभूत् तदा तत् निरुद्धम् इति उच्यते अग्रे गत्वा मनसः कृष्णता आपत्तिः एका निरुद्धस्थितिः मनः विलीनमेव भवति when the mind has just evaporated mind is not there तथा अग्रिमस्थिति वयं योगशास्त्रं न पठामः वेदमेव पठामः तत्र तद् अनन्तरं तद् असम्प्रज्ञात समाधिः निर्बीज समाधिः तेन मोक्षः इत्यादि सर्वम् अग्रे परन्तु अस्माकं नित्य निरन्तर जीवने किम् आवश्यकं निरुद्ध स्थितिं किञ्चित् दूरे स्थापयामः अस्माकं चित्त ऐकाग्र्यम् आवश्यकम् एकाग्रता सिंगल पॉइंटेड फोकस बुद्धः अधुनापि बुद्धः पतञ्जलि महर्षिः अधुनापि पूज्यते अन्ये सर्वेपि योगशास्त्रकाराः अधुनापि पूज्यन्ते इति चेत् ते चित्त ऐकाग्र्येण यत् सम्पादितवन्तः यत् दत्तवन्तः तद् चिरकालं तद् ज्ञानं तिष्ठति अतः एकाग्रतया डीप वर्क इति उच्यते शैलो वर्क नास्ति अधुनापि लोके इदानीं प्रोडक्टिविटी विषये बहवः पुस्तकानि लिखन्ति किल तत्र सर्वत्रापि किं सूत्रं मूलभूतं किं ज्ञानमस्ति इति चेत् ऐकाग्र्यमेव डीप वर्क करणीयं चेत् एकाग्रता आवश्यकी अन्यत् सर्वं दूरे स्थापनीयं तत्र नाना उपायाः भवन्ति अस्माकं शास्त्रकाराः अपि एतावत् ज्ञानं दत्त्वा गतवन्तः किमर्थं ते अपि डीप वर्क कृतवन्तः चित्त ऐकाग्र्येण कार्याणि कृतवन्तः तदा द नॉलेज विल बी कॉम्प्रिहेन्सिव कंप्लीट if we are working on something with a distracted mind we may leave so many loopholes yet research karyam va bhavatu many people are involved in research अत्र कुत्र दोषाः भवन्ति इति चेत् चित्त ऐकाग्र्यं नास्ति चेत् we miss out so many aspects सामान्य गृहकार्यं वा भवतु तत्र एकाग्रता नास्ति चेत् बहवः दोषाः सम्भवन्ति अतः जीवने तत्र एकाग्रता आवश्यकी तेन एव we can make some useful contribution अनन्तरम् अस्माकं सुखं सन्तोषः अपि तेनैव भवति ओ I should have noticed this अहं त्यक्तवान् तेन कारणेन one slip so many mistakes will happen and people will repent later अतः जीवने साफल्यार्थमपि ऐकाग्र्यम् आवश्यकम् जीवने if we don't want to repent also we need ekagrata tat asmakam for our mistakes tarihi to reduce minimize to bring to the best possible extent to the nil state दोष निवृत्तिः यदि कर्तव्या तादृश दोषाणां निवृत्तिः यदि करणीया चित्तस्य एकाग्रता आवश्यकी अतः इहलोके अग्रे च अस्माकं जीवनस्य परमोद्देश्यं नाम धर्म अर्थ काम मोक्षाणां प्राप्त्यर्थमपि चित्त ऐकाग्र्यम् आवश्यकं धर्म अर्थानामपि धर्म अर्थ कामानां कृते अपि चित्त ऐकाग्र्यम् आवश्यकं मोक्षस्य कृते अपि चित्त एकाग्रता आवश्यकी तदर्थं बहवः उपायाः अस्माकं शास्त्रे उक्ताः तेषु एकः उपायः अस्य मन्त्रस्य जपः किञ्चित् मन्त्रस्य जपः उच्चारणं तदर्थचिन्तनं कुर्मः चेत् मनः शान्तं भवति तेनापि तत्र मन्त्रेणापि वयम् अनुगृहीताः भवामः तेन चित्तस्य तत्र ये अन्तराय चित्त ऐकाग्र्यं प्राप्तुं वयं प्रयत्नं कुर्मः अस्माकं बहवः अन्तरायाः आगच्छन्ति अन्तरायः नाम हिण्ड्रन्सेस् तत्सर्वमपि निवारयति एषः मन्त्रः कथं निवारयति जप्यं मन्त्रमाह इति से जपः करणीयः
ओ अद्य कक्षायां मया अस्य मन्त्रस्य अर्थः उच्चारणं सर्वं श्रुतं, तर्हि मम इतः परं विघ्नाः एव न भवन्ति इति न। यदि जपः क्रियते तज्जपः तदर्थभावनं, यदा इदं क्रियते निरन्तरं तत् जीवने तस्य आवृत्तिः अनुवर्तनं यदा क्रियते तदा मन्दं मन्दं मन्दम् एकाग्रताम् उद्दिश्य वयं गन्तुं शक्नुमः। भवतु सामान्यतः के तत्र अन्तरायाः भवन्ति अस्माकं जीवने एकाग्रतां प्राप्तुं विघ्नाः के भवन्ति इति चेत् तत् पतञ्जलि महर्षिः तत्र तेन महर्षिणा अत्यन्तं परमकारुणिकेन तत्र भाष्ये उक्तं, तेषां सूत्रे एव उक्तं, तत् वेदभाष्यकारः तद् विवृणोति। वैशिष्ट्यं पश्यन्तु, इदानीं यो वेद अवगमनमपि योगद्वारा, तद् वयं न कुर्मः। इदानीं योगे सर्वत्र लोके योगः प्रसिद्धः, तेन कारणेन योगमुखेन वेदार्थं पठामः इति प्रयत्नः एव न कृतः। प्राचीनाः एव वेदभाष्यकाराः योगमुखेनैव वेदार्थं बोधयन्ति। तर्हि वेदः योग योगस्य वैशिष्ट्यम् आपादयति। तर्हि योगः वेदः भिन्नः योगः भिन्नः इति नास्ति। वेद एव योगः, वेदे एव तत्र वैदिकमन्त्राणाम् अर्थावगमनाय तत्र योगिक् मेकानिक्स् तद्यदस्ति तत् ज्ञातव्यं। तत्पुरस्सरमेव तत्र वेदार्थे अस्माकं प्रवृत्तिः समीचीना भवति इति। योगस्य वेदस्य च अत्यन्तं इंटरट्वाइन्ड कनेक्शन वयम् अत्र द्रष्टुं शक्नुमः। स्वयं भाष्यकाराः कथयन्ति, के विघ्नाः अनेन मन्त्रजपेन अर्थभावन पुरस्सरेण मन्त्रजपेन तत्र निवारिताः भवन्ति चेत् व्याधिः, प्रसिद्धः व्याधिः, तत्र अस्माकं वात पित्त कफानां विकारः भवति, तेन व्याधिः उत्पद्यते। व्याधिः एकः अन्तरायः चित्त एकाग्रतायाः। व्याधिग्रस्तः यः कश्चन शिरोवेदना अस्ति, कंठ पृष्ठ ग्रीवा वेदना अस्ति, जानुवेदना अस्ति, पृष्ठवेदना अस्ति, उदरवेदना अस्ति इत्यादि नाना व्याधयः भवन्ति। व्याधिग्रस्तः किं चित्त एकाग्रतां प्राप्नोति? नैव प्राप्नोति। अतः व्याधिः चित्त एकाग्रता भञ्जकः, नाशकः। अनन्तरं स्त्यानम् अकर्मण्यता चित्तस्य, यथा मया पूर्वं विवृतं मूढत्वं, चित्तं किमपि कर्म कर्तुमेव न वाञ्छति। एवम् एकत्र यथा भल्लूकाः हैबर्नेशन् मध्ये भवन्ति, तथा चित्तमपि कदाचित् हैबर्नेट् मध्ये स्टेट् मध्ये भवति खलु, तत् स्त्यानम् इत्युच्यते। अनन्तरं चित्तं हि कदाचित् तमो गुण बहुलत्वेन व्यापार अयोग्यं सत् मूढं भवति, स्वयम् आचार्याः कथयन्ति मूढम्। अनन्तरं संशयः, उपास्य अनिश्चय राहित्यं, नाम यत् करणीयं, ओ इदं करणीयम्, इदानीम् अत्र जप अनुष्ठानादि विषये यदा उच्यते कस्य उपासना करणीया, रामस्य उपासनं करणीयं वा, कृष्णस्य उपासनं करणीयं वा, शिवस्य उपासनं करणीयं वा इति। यतोहि अस्माकम् इदानीं बहूनि मूलानि सन्ति, इंटरनेट अस्ति, गूगल अस्ति, चैट जीपीटी अस्ति, एवं बहूनि मूलानि बहून् विषयान् कथयन्ति। अतः तर्हि कस्य ध्यानं कुर्मः इति अस्माकं वी आर स्पॉइल्ड फॉर सो मेनी इनपुट्स। तस्मात् कारणात् अनिश्चयः भवति। नाम कश्चित् गुरुः उपसर्पणीयः, तस्य अनुग्रहेण सः यद् बोधयति तत् स्वीकर्तव्यं। किञ्चित् श्रद्धायां न्यूनता यदा भवति तदा संशयः, अनिश्चयः, निश्चयराहित्यं संशयः, तस्मात् सोऽपि विघ्नः। एतदस्ति चेत् एकाग्रता भवति वा? न भवति। उपासनस्य कदाचित् विस्मृतिः प्रमादः, यत् कर्तव्यम् एतत् संदर्भे उपासनं, जीवने यद्यत् कर्तव्यं तस्य विस्मरणं, यद्यत् समये कर्तव्यं तस्य विस्मरणं प्रमादः इत्युच्यते। देशे काले यद्यत् कर्तव्यं तत्सर्वं विनिश्चित्य विलिख्य यदि क्रियते समीचीनं, न क्रियते चेत् दोषः भवति। तसोपि एकः यदि समये किञ्चित् न क्रियते पुनः चित्तस्य चाञ्चल्यम्, ओ मया करणीयम्, यदा अन्यत् कर्म कर्तुं प्रवृत्ताः
ओ मया तत् समये कर्तव्यमासीत् मया विस्मृतमिति तदपि चित्त एकाग्रतां भञ्जयति। पश्चात् करिष्यामि इति उपेक्षा आलस्यम् अनन्तरं करोमि प्रोक्रास्टिनेशन् इति यद् उच्यते श्वः पश्यामः कापि त्वरा नास्ति इति कीप् पोस्ट्पोनिङ्ग् सो तद् आलस्यम् इति उच्यते। वैराग्यराहित्यम् अविरतिः अविरतिः नाम रेस्ट्लेस्नेस् सम् अमौण्ट् आफ् वैराग्यम् इस् आल्सो नीडेड् पर्याप्तं बहु भुक्तं बहु अनुभूतम् अलम् किंचित सद्विषये मनः प्रवर्तयामः कियत्पर्यन्तं वा तत्रैव विषयासक्ताः तत्रैव पतिताः भवामः किंचित् ततः मनः उत्कृष्य सद्विषयेषु प्रवर्तयामः इत्यादि यदस्ति तद् वैराग्यं तद् राहित्यं फालिंग by own pre-framed tendencies so तद् अविरतिः इति उच्यते। भ्रान्ति दर्शनम् उपास्य वस्तूनि अन्यथा निश्चयः भ्रान्ति दर्शनम् सो यत् कर्तव्यं तद् विरुद्धं यदा क्रियते तद् भ्रान्ति दर्शनम्। चित्तैकाग्रस्य उत्तरोत्तर अभिवृद्धिराहित्यम् अलब्धभूमिकत्वम्। मया किञ्चित् अनुष्ठानं क्रियते मम लेट् मै फोकस् डेवलप् नाम यदा किञ्चित् प्रतिदिनं योगकक्षां गच्छामि किञ्चित् ऐ शुड हाव् बीन् बेटर् फ्रॉम लास्ट month when I started going to the yoga class मया इदानीं किञ्चित् वा तत्र there should have been a change when we don't perceive the change तदा किं भवति इति चेत् अलब्धभूमिकत्वम् I have climbed I have reached a higher ground लब्धभूमिः इति तादृशभावः यदि न उदेति तत्र there may be many loopholes gaps from our own side also तस्मात् सः भावः यदा उदेति कर्तव्यस्य विषये मनः च्युतं भवति तत् न तिष्ठति अनन्तरम् अनवस्थितत्वं बहु प्रयत्नेन चित्त एकाग्रतां किञ्चिदिव सम्पादितवन्तः भवामः पुनः तत्र losing the ground gained again due to various other factors कदाचित् उपासने प्रवृत्तिः कदाचित् यागदानादौ कदाचित् कृषि वाणिज्यादि इत्यादौ इति अनवस्थितत्वं कदाचित् I will sometimes I will sit for meditation sometimes I will do yajna dana etc sometimes I will go and do business and other things so the mind taking up different things for doing so many see so not staying with one particular things though you have progressed किंचित प्रगतिः साधिता अस्ति why don't you consolidate it पुनः एतद् अन्यविषयस्य स्वीकरणं किमर्थम् इति अनवस्थितत्वम् एतद् अहम् उपासनसन्दर्भे उक्तवान् जीवनस्य नाना अस्माभिः स्वीकृतविषयस्य वयं जानीमः अस्माकं I can depending on my aptitude and attitude एतत् मया कर्तव्यमिति वयं जानीमः ततः एते सर्वेपि विषयाः विचालयन्ति अस्मान् अतः एते सर्वेपि अन्तरायाः तेषाम् अन्तरायाणाम् उपशमनं कर्तव्यं तदा एव जीवने प्रगतिः भवति सार्थकता भवति सन्तोषः अपि भवति इति आरम्भे मया उक्तं तर्हि तदर्थम् एतावत् चिन्तितवन्तः सो एतद् विषये एकं पुस्तकमेव लेखितुं शक्नुमः एकैक विषयः एकं चैप्टर् भवति तर्हि वैदिक वे ऑफ डीप वर्क इति वक्तव्यं चेत् एतदाधारेण वक्तुं शक्नुमः एकं बेस्ट सेलर कर्तुं शक्नुमः एतदाधारे एतादृश बेस्ट सेलर आइडियास् बहु सन्ति अस्माकं वेदे शास्त्रे इत्यादि अतः बहवः तद् आधारेण उपनिषदादिकम् उल्लिखन्तः इदानीमपि बेस्ट सेलर्स् बहवः दृश्यन्ते अतः अत्र तादृश बहवः अंशाः तत्र सन्ति तर्हि एतादृश विघ्नस्य उपशमनार्थमेव अयं मन्त्रः आगतः इति तर्हि अस्य मन्त्रस्य विनियोगः इति अस्य मन्त्रस्य उपयोगस्तथा अस्माभिः कर्तुं शक्यते इति तर्हि त्रयः भागाः अस्य मन्त्रस्य अस्ति इति उक्तम् तस्य प्रथमभागं वयं पश्यामः यत्र चत्वारि वाक्यानि सन्ति शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः अत्र कस्य शब्दस्य आवृत्तिः अस्ति अथवा केषां शब्दानाम् आवृत्तिः अस्ति यः कोऽपि अन्म्यूट् कृत्वा वदति वा
शम् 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 इति एकशब्दस्य शम् इत्यस्य शब्दस्य आवृत्तिः अस्ति। अन्यः कोऽपि शब्दः आवर्तितः अस्ति वा? नो नः नः इति सत्यं सम्यक् सर्वैः अवलोकितं सम्यक्। शम् इति एकः शब्दः शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्र एकं द्वे त्रीणि चत्वारि पञ्चवारं तस्य शम् इति शब्दस्य अनुवृत्तिः अस्ति। नः इत्यपि शब्दः तस्य अनुवर्तनम् अस्माभिः दृष्टं। वेदमन्त्राणाम् एवमेव भवति। इट्स् वेरी कैण्ड् आफ् नाम रेपिटेशन् कर्तुं शब्दानामपि रेपिटेशन् आवश्यकं। जपार्थं खलु वेदमन्त्राः भवन्ति। तत्र जपसन्दर्भे तत् रीइन्फोर्स् कर्तुम् अस्माकं का प्रार्थना तद् रीइन्फोर्स् कर्तुमपि शब्दानां भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः इति अन्येषुपि मन्त्रेषु वयं तत् रेपिटेशन् इति पश्यामः। तद् वैशिष्ट्यम् आवहति जपार्थत्वात् तेषां भवतु। तर्हि सः मन्त्रः अत्र अस्मिन् मन्त्रे शं नः इति शब्दद्वयं तस्य आवृत्तिः अस्माभिः दृश्यते। तर्हि शं नः इति चेत् कः अर्थः? शं नाम किं? सुखः सुखहेतुः। शं नाम सुखहेतुः। शम् इति सुखमपि सुखहेतुः अपि। अतएव शम्भुः शङ्करः इत्यादि यदा शब्दानां वयम् इत्यादि प्रसिद्धशब्दाः ते शं करोति इति शङ्करः सुखं ददाति इत्यर्थः। स एव शङ्करः इति उच्यते। शम्भुः शं भावयति यथा सुखं भवति तथा कल्पयति सः शम्भुः इति। अतः शम्भुः शङ्करः इत्यादि सर्वेपि शब्दाः शम् इत्यस्मात् वेदशब्दादेव आगता। तर्हि सुखं सुखहेतुः वा इति। तत्र नः इति चेत् अस्माकम् इत्यर्थः। अस्माकं सुखहेतुः भवतु सुख उत्पादकः भवतु सुखकारणं भवतु इति प्रार्थना। शं नः कः अस्माकं सुखकारणं भवतु। अत्र सुखं नाम किम् इति किञ्चित् चिन्तनीयं। सुखं नाम किम् इति सुखम् इति वयं यदा शब्दस्य प्रयोगं कुर्मः समीचीन सोफा मध्ये पादौ प्रसार्य एवं निद्राकरणं सुखं वा तदपि सुखमेव न, किन्तु तद् यथार्थं सुखं वा इति अस्माभिः चिन्तनीयं। बहुकालं तथा स्वपितुं वयं न शक्नुमः पुनः उत्थातव्यमेव। बुभुक्षा पिपासा अस्मान् सर्वान् अपि बाधते। तर्हि सुखं नाम यत् मनसः अत्यन्तं तत्र शान्तिं प्रयच्छति समाधानं प्रयच्छति तथा च निरन्तरं येन वयम् आनन्दिताः जीवाम मम जीवने सार्थकता अस्ति एतत् करणेति सर्वदा सः भावः उदेति। तादृश सार्थक्यभावेन कर्मणि वयं प्रवृत्ताः मनस्समाधानपुरस्सरं निरन्तरं तत् कर्तुम् उद्युक्ताः यदा भवामः तदा जीवने वेल् सेटल्ड सुखं सुखी अस्ति इति तथा उच्यते। बिकास् इस् वेरी क्लियर् किं करणीयं कथं करणीयं निरन्तरं सः निस्सङ्कोचं अनन्तरं अविक्षिप्ततया विक्षेपरहिततया तत्र सन्तोषेण प्रवर्तते सः सुखी इति उच्यते। तर्हि कथं तत् सुखं प्राप्यते? पूर्वं बहु विस्तरेण चर्चितम् अस्माभिः। यः एकाग्रः भवति यः योग अंतराय रहितः भवति व्याधिस्त्यान संशय प्रमाद आलस्य अविरति भ्रांति दर्शन अलब्ध भूमिकत्व अनवस्थितत्वादि रहितः एकाग्रता युक्तः सः एव सुखी इति वयं वक्तुं शक्नुमः पूर्वतन चिन्तनम् अनुवर्तयन्तः। तर्हि सुख शब्दस्यापि देयर इज अ डेफिनिशन वेरी क्लियर डेफिनिशन and very solid definition इति वयं वक्तुं शक्नुमः। वास्तविकं सुखं नाम अंतराय राहित्यं एकाग्रता साहित्यम् एकाग्रता युक्ततया अंतराय रहिततया जीवने येन यद् उद्देश्यं वयं गृहीतवन्तः तत्र गमनमेव सुखम् इति। सुख कारणं भवतु अस्माकं नः प्रार्थना अपि तत्र बहुवचने अस्ति अस्माकं नः एषा प्रार्थना एतत् मम मदर्थं न स्मरितः ये भवन्ति सर्वान् उद्दिश्य अत्र प्रयोजनद्वयम् एकं तावत् वसुधैव कुटुम्बकम् इति विशालं चिन्तनं
केवलम् अहं सुखी इति पर्याप्तं न। यथा ममैव सुखं तथा अन्येषामपि एतादृशी स्थितिः भवतु इति विशालभावना। तदपि वसुधैव कुटुम्बक भावनां पुरस्कृत्य वयं नः अस्माकम् अस्माकं नः इति प्रार्थना। अन्यदपि वक्तुं शक्नुमः, अहं सुखी अस्मि, अन्ये सर्वे सुखिनः न भवन्ति चेत् मम सुखमपि तेन बाधितं भवति। अतः मम सुखं यथा अस्ति तथा अन्येषामपि सुखम् अस्ति चेत् समाजे सर्वेषामपि सुखं, कुटुम्बे सुखं, अनन्तरं तत्र वयं यत् कम्युनिटी मध्ये भवामः तत्र सुखं सर्वत्र एवम् अस्ति चेत् तदा वास्तविकं सार्वत्रिकं सुखं सिद्ध्यति। अतः अपि नः, अत एव मया उक्तं वेदशब्दानां नाना अर्थाः भवन्ति इति। नः इति एकस्यैव कथं बहवः अर्थाः, द्वौ अर्थौ वा अस्माभिः चिन्तयितुं शक्यौ, अविरुद्धौ एव, शास्त्रमार्ग अविरुद्धौ एव एतौ द्वौ अर्थौ स्तः। तस्मात् एवम् अस्माकं सुखं भवतु इति सुखकारणः सुखकारणीभूताः भवन्तु इति प्रार्थना। के अस्माकं सुख कारण स्थानीयाः भवन्ति, केषां सकाशात् सुखम् अस्माभिः प्रार्थ्यते इति चेत् शन्नो मित्रः, मित्रः नः शं भवतु, वरुणः नः शं भवतु, अर्यमा नः शं भवतु, इन्द्रः नः शं भवतु, बृहस्पतिः नः शं भवतु, विष्णुः उरुक्रमः नः शं भवतु। नाम मित्रः अस्माकं सुखकारणं भवतु, वरुणः अस्माकं सुखकारणं भवतु, अर्यमा अस्माकं सुखकारणं भवतु, इन्द्रः अस्माकं सुखकारणं भवतु, बृहस्पतिः अस्माकं सुखकारणं भवतु, उरुक्रमः विष्णुः अस्माकं सुखकारणं भवतु इति एते षड् देवाः, एताः षड् देवता विशेषाः मित्र वरुण अर्यमा इन्द्र बृहस्पति विष्णवः, एते षड् देवाः अस्माकं सुखकारणं भवन्तु इति प्रार्थना। एकैकस्यापि तत्र प्रयोजनमस्ति, एकैकस्मादपि वयं सुखं प्रार्थयामहे खलु। किमर्थं? तर्हि शन्नो मित्रः, मित्रः नः शं भवतु। मित्रः कथम् अस्माकं सुखकारणं भवति इति वयं किञ्चित् पश्यामः। एते षड् देवाः सन्ति खलु, एताः षड् देवताः सन्ति खलु, दीस् आर् द प्रिसैडिङ्ग् डीटीस्, अधिदेवताः इति उच्यन्ते। तत्र आचार्य सायणस्य भाष्ये तत्र एवम् उक्तम्, अन्हः प्राणस्य अभिमानी देवता मित्रः। मित्रः इति एकः देवः यः अस्ति सः अन्हः प्राणस्य च अभिमानी इति उच्यते। नाम ही प्रिसैड्स् ओवर् द डे टाइम, अन्हः and प्राणः, द्वयोः अभिमानी मित्रः इति। बहुषु वेदवाक्येषु एतत् सर्वम् उक्तमस्ति। मित्रो नाम वैदिकः देवः, सः अन्हः प्राणस्य च अभिमानी इति उक्तमस्ति। तत्र वयं संस्कृतभाषायां मित्रम् इति शब्दस्य प्रयोगं कुर्मः नपुंसकलिङ्गे। मित्रम् इति वयं यदा प्रयुञ्ज्महे फ्रेंड इति अर्थः भवति, परन्तु मित्रः इति यदा पुल्लिङ्गे तस्य प्रयोगं वयं कुर्मः तदा तत्र सन्दर्भानुगुणं वेदे तस्य अर्थः भिद्यते। उदाहरणार्थं तत्र अन्यः एकः सूर्यसम्बद्धः एकः मन्त्रः अस्ति, उद्यन्नद्य मित्रमहः आरोहन्नुत्तरान् दिवम् इति मन्त्रे मित्रमहः, मित्रमहः इति प्रयोगः अस्ति। सूर्यम् उद्दिश्य इट इस् अ फ्रेंडली लाइट इति प्रयोगः अस्ति। मित्र महः मीन्स लाइट, मित्रमहः। अतः सः अर्थः सूर्यदेव सन्दर्भानुगुणं भाष्यानुगुणम् अस्माभिः तत्र अर्थभेदः वक्तव्यः। तर्हि मित्र शब्दः सूर्यार्थे अपि वेदे दृश्यते, परन्तु मित्र शब्दः डे टाइम अन्हः अपि अभिमानी देवता इति रूपेणापि अनेके मन्त्राः सन्ति। प्राणस्यापि सः अभिमानी देवता इत्येतदर्थमपि तत्र भाष्ये
बहवः मन्त्राः तत्र उल्लिखिताः वर्तन्ते। अतः तत्सर्वं सङ्कलय्य अस्माकं सायणाचार्याः कथयन्ति। सो डे टैम् कदा सुखं वयं कदा प्राप्नुमः? यदा अस्माकं डे टैम् सम्यक् भवति तदा तस्य प्रिसैडिङ्ग् देवता सः प्रार्थ्यते, अस्माकं लेट् अवर् डे टैम्स् बी प्लेसेंट इति प्रार्थना। कथम् अस्माकं डे टैम् प्लेसेंट भवति इति चेत् समीचीन प्रकाशः भवेत्, तत्र सूर्यः इत्यपि अर्थः अत्र यदि स्वीकर्तुं शक्यते तर्हि तत्र सूर्यस्य प्रकाशः भवेत्, समीचीनः नाम दिवा समयः अनुकूलः भवेत्, नाम तत्र वातावरणं न अत्यन्तं विकृतं स्यात्। नाम वयं शैत्यकाले स्मः अधुना सर्वदा अन्धकारः इति चेत् तत्र सैड् इति उच्यते खलु, सीजनल अफेक्टिव डिसऑर्डर इति। दिवे दिवासमये अपि अन्धकारः आधिक्येन भवति चेत् ओ सर्वदापि अन्धकारः इति मनः तत्र प्रक्षुब्धं भवति। परन्तु तादृश क्लेशाः न उद्भवन्तु, तत् मैटर ऑफ नेचर। परन्तु एतत् सर्वं भारते अस्य उद्भवः इति एतेषां मन्त्राणाम् इति कृत्वा सामान्यतः भारते दिवासमयस्य तत्र प्रकाशः निरन्तरं समीचीनः भवति। दिवासमये अपि वातावरणे यदि दोषाः भवन्ति, इदानीं कैलिफोर्निया प्रदेशे अत्र फॉरेस्ट फायर्स इत्यस्ति, सो अत्यन्तं प्रकाश तावत् न अपेक्षितं, तावत् औष्ण्यं तावान् प्रकाशः न आवश्यकः, दिवारात्रं ज्वलति। बहूनां तत्र कष्टम् उत्पन्नम् अस्ति, अत्यन्तं मनः खिन्नं भवति तेन। तादृश उत्पाताः न भवन्तु इति तस्य प्रिसैडिंग डेटी अस्ति मित्रः इति। अतः नो कैटास्ट्रोफ्स, नो डिफिकल्टीज इन डे टाइम, नाम आध्यात्मिक आदिदैविक नाम देवतानाम् अनुग्रहेण लेट देयर बी नो कैटास्ट्रोफ्स इन डे टाइम, नो कैलामिटीज इन डे टाइम इति प्रार्थना। सो अस्माकं वी आर इन एतद् किञ्चित् विशालरूपेण किञ्चित् चिन्तयामः चेत् सर्वस्यापि कार्यस्य मदधीनत्वम् अस्ति वा इति चेत् न। am I the controller of everything? No, only I have control over a few factors. तर्हि those factors for which I don't have control, तर्हि मया किं कर्तुं शक्यते? प्रार्थना कर्तुं शक्यते। नाम in those factors which I think I have control, तत्रापि प्रार्थना पुरस्सरम् अस्माभिः विनम्रतया प्रयत्नः कर्तव्यः। तर्हि इदानीं नेचुरल कैलामिटीज सर्वं न भवेत्, डू आई कंट्रोल टू सम एक्सटेंट, ओके, सस्टेनेबल वे ऑफ लिविंग सर्वं कृत्वा अस्माभिः कांट्रिब्यूट कर्तुं शक्यते। परन्तु अन्यथा किं कर्तुं शक्यते? ओ कैलामिटी आगतं, कैलामिटी आगतं, कैलामिटी आगतम् इति मनसः एंग्जाइटी वर्धनापेक्षया प्रार्थना कर्तुं शक्यते। सो प्रेयर्स, they are the panacea for anxiety, for the global issues about which we cannot do a very major change। तदर्थं प्रार्थनानां वैशिष्ट्यम् अस्ति। तर्हि वयं यद् अस्माकं स्तरे कर्तुं शक्यते तत् कुर्वन्तः अस्माकं मनः स्वस्थं कथं रक्षितुं शक्नुमः इति चेत् सर्वेषां हितं भवतु इति प्रार्थना। तर्हि सर्वेषां दिवासमयः नः इत्युक्तं, सर्वेषाम् अस्माकं दिवासमयः अत्यन्तं तत्र सुखयुक्तः भवतु, तदर्थं मित्रः अनुगृह्णातु इति। भवतु समीचीनं। मम वैयक्तिकस्तरे तत्र सुखं प्राप्तुं मया किं कर्तव्यम् इति चेत् मम प्राणः शक्तियुक्तः भवेत्, तदा अहम् ऐ विल् बी एनर्जैज्ड। अस्माकं शास्त्रे योगशास्त्रे उच्यते हृदि प्राणः इति, नाम बाह्यात् बाह्यप्रपञ्चात् अस्माकं शरीरं प्रति ऑक्सीजन आगच्छति खलु, तद् ग्रहणकार्यं येन क्रियते वायु विशेषेण अस्माकं शरीरे शरीरान्तः सञ्चारी वायुः प्राणः, यः प्रयत्न विशेषः, यः प्राण विशेषः, यः शक्ति विशेषः इति वक्तव्यं, यः शक्ति विशेषः बाह्यात् वायुम् आचामति, अन्तः स्वीकरोति, सः शक्ति विशेषः प्राणः इत्युच्यते। ऑक्सीजन विना अस्माभिः जीवनं कर्तुं न शक्यते खलु। तस्मात्
यया शक्त्या अस्माभिः बाह्यप्रपञ्चात् शरीरार्थं तत्र ऑक्सीजन इत्यादि शक्तिः स्वीक्रियते सा प्राणः इति उच्यते। मम प्राणः यदि समीचीनः तर्हि किं भवति? इदानीं किमपि फारेस्ट फायर नास्ति, अतिवृष्टिः नास्ति, अनावृष्टिः नास्ति, सम्यक् अस्ति वातावरणं, परन्तु मम आरोग्यं सम्यक् नास्ति, अहं सम्यक् न श्वसिमि, नाम अहं बाह्यप्रपञ्चात् सम्यक् ऑक्सीजन इत्यादि स्वीकर्तुम् असमर्थः अस्मि। मै ब्रेत् इस् शार्ट्, लेबर्ड। किमर्थं? तस्य बहूनि कारणानि भवन्ति। ऐ डोंट टेक केयर ऑफ माय हेल्थ एट ऑल। तदा किं भवति इति चेत् ऑक्सीजन न्यूनं भवति। तस्य बहूनि मेडिकल कारणानि भवन्ति खलु। तर्हि वन ऑफ द रीजन्स इज नेग्लेक्टिंग वन्स हेल्थ। तर्हि अस्य प्राणस्य अपि अधिदेवता मित्रः। ओ प्रतिदिनम् अहम् आत्मानं स्मारयामि यत् ओ मम प्राणः समीचीनः भवतु, तदर्थम् अहं प्रयत्नं तदेव आरम्भे मया उक्तं। प्रार्थना प्रयत्नः, यो यमर्थं प्रार्थयते तदर्थं च ईहते क्रमात्। प्रार्थनायां केवलं प्रार्थना न भवेत् प्रार्थना स्मारयेत् यत् जीवने मया इदं कर्तव्यम् इति। तस्मात् ओ तत् प्रातः अहं यदा शन्नो मित्रः इति अहं वदामि, ओ तर्हि ऐ हैव टू टेक केयर ऑफ माय प्राण, लेट मित्र एंगेज माय माइंड इन दैट डायरेक्शन इति प्रार्थना। तदेव मया उक्तं, न देवा दण्डमादाय रक्षन्ति पशुपालवत् यं हि रक्षितुमिच्छन्ति बुद्ध्या संयोजयन्ति तं। तर्हि अस्य प्रार्थनस्य कः अर्थः? इदं प्रार्थनं यदस्ति तस्य कः अर्थः? मित्रः यः देवः अस्ति सः मम बुद्धिं तथा योजयतु येन अहं मम प्राणरक्षणे अथवा मम प्राणशक्तेः वर्धने प्रयत्नरतः भूयासम् इति प्रार्थनायाः। if we rephrase and understand the entire context, तर्हि एवम् अर्थः भवति। तर्हि मम पश्यतु, यथा एकं वैश्विक शान्त्यर्थं प्रार्थना, let there be no calamities, no disturbances in the nature, अतः डे टाइम सर्वेषामपि अनुकूलं भवतु। तद् डे टाइम अनुकूलं चेदपि हाउ कैन आई यूटिलाइज इट वेल? मीन्स यदा मम प्राणः समीचीनः, यदा आई एम एनर्जेटिक, आई एम हेल्दी by having good oxygen supply to myself, tada aham diva samayasya sadupayogam kartum shaknomi. I can be productive, I can be focused. So अत्रापि चित्त विक्षेपः भवति, अत्रापि चित्त विक्षेपः भवति। कैलामिटीज अस्ति, बहु क्लेशः अस्ति इति चेत् वयं तत्रापि विचलितं भवति मनः। आरोग्यमपि समीचीनं नास्ति इति चेत् विचलितं भवति मनः। तर्हि मित्ररूपः यः देवः, दिवासमयस्य रक्षकः, यश्च प्राणस्य अभिमानी, सः सुखकारणं भवतु इति प्रथम प्रार्थना। अनन्तरं समीचीनं, बहु गभीरमस्ति। एकेनैव मन्त्रेण अस्माभिः सर्वं समापयितुं शक्यते, परन्तु बहवः मन्त्राः सन्ति। द्वितीयः मन्त्रः अस्ति, केवलं डे टाइम सम्यक् अस्ति चेत् अलं वा, तर्हि नाइट टाइम किमपि अस्ति वा इति चेत् अग्रिमं शन्नो मित्रः शं वरुणः, वरुणः अपि शं भवतु इति। एतद् वेगेन समापयामि, समयः समाप्तः। अस्य उल्लेखं केवलं करोमि, विवरणम् अग्रे करोमि। वरुणः कस्य कीदृशं सुखं ददाति? यथा अस्माकं रात्रिकालः सुखमयः भवेत्, तथा वरुणः अनुगृह्णातु। अपानवृत्तिः अपि यथा सम्यक् कार्यं कुर्यात्, अपानशक्तिः अपि यथा सम्यक् कार्यं कुर्यात्, तथा अपि सः अनुगृह्णातु। अतः एतस्य कः अर्थः इत्यस्य विवेचनं वयम् अग्रे चिन्तयामः। परन्तु अत्र स्थगयामि। ये केऽपि प्रश्नाः स्युः तच्चर्चां वयं कर्तुं शक्नुमः। अत्र मदीय एतत् समापयामि। नमस्ते महोदय, अत्र मन्त्रे क्रियापदं नास्ति। शं नो मित्रः। अध्याहर्तव्यं नाम यु हाव् टु सप्लै इट्।
शं सुखहेतुः भवतु इति भाष्यकारः अत एव भवतु इति क्रियापदं योजितवान्। श्लोकरचनासन्दर्भे अपि कदाचित् कवयः किं कुर्वन्ति इति चेत् क्रियापदं त्यजन्ति। वस्तुतः तत्र अस्ति भवति इत्यादि क्रियापदानां तत्र अनुच्चारणे अपि तेषाम् अस्तित्वं विभाव्यते। तादृश कन्वेन्शन् अस्ति संस्कृतभाषायां। तस्मात् सुखहेतुः भवतु, लेट् हिम् बी, लेट् मित्र बी, तद् बी इत्यस्ति खलु, तत् अध्याहृत्य वक्तव्यम्। The obvious is to be supplied, that's all, for clarity. प्रश्नः एव प्रष्टव्यः इति नास्ति, आशयः अपि वक्तुं शक्यः। महोदय, तत्र QR कोड् स्केन् कृत्वा एकं ब्लाक् स्पाट् प्राप्तं। तद्विषये किमपि वदति वा? तत् स्वयं विवरणं ददाति महोदय। तत्र के मन्त्राः सन्ति, आङ्ग्लभाषया मया विवरणं तत्सर्वं कृतमस्ति। तद्विषये तत्र अधिकविवरणं प्राप्तुं शक्यते। अत्र संस्कृतभाषया प्रवृत्तिः। अस्तु। केषां मन्त्राणां विवरणं कृतमस्ति इति तत्र आवलिः दृश्यते, तत्र आङ्ग्लभाषया, इदं संस्कृतम्। नमस्ते महोदय। आम् महोदय, तत्र पञ्चप्राणाः सन्ति किल, तत्र आम् अपा प्राणः अपानः एव तत्र सूचयति। एतत् किमपि कारणमस्ति वा, अथवा आम् सत्यं महोदय। प्राणः, अपानः, व्यानः, उदानः, समानः इति पञ्चप्राणाः भवन्ति। पञ्च उपप्राणाः अपि सन्ति। देवदत्तः, धनञ्जयः, नागः, कूर्मः, कृकलः इत्यादि पञ्च उपप्राणाः। वस्तुतः दशप्राणाः इति उच्यन्ते किञ्चित् योगसम्प्रदाये, परन्तु द्वौ प्राणौ अपि विशिष्य उच्यते। तत्र तत्र प्राणापानौ इति द्वयोः अपि उल्लेखः अस्ति। गीतायामपि वयं द्रष्टुं शक्नुमः। अपाने जुह्वति प्राणं, प्राणे पानं तथा परे, प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः इति। अतः यथा पञ्चप्राणस्य एकः सम्प्रदायः अस्ति, दशप्राणानां सम्प्रदायः अस्ति, प्राणद्वयस्यापि प्राणापानयोः उल्लेखविषये अपि एकः सम्प्रदायः अस्ति। अतः एवं नानाभेदाः सन्ति। तत्र प्राणद्वयस्य यत् कन्वेन्शन्, यः सन्दर्भः अस्ति, तदाधारीकृत्य अयं मन्त्रः कृतः अस्ति। तस्य विवरणम् अग्रे करिष्यामि। अस्तु, धन्यवादः। यतोहि पर्याये यदा अपानस्य विवरणं क्रियते तदा इदं पूर्णतया इट् विल् बि अड्रेस्ड् कम्प्लीट्लि। अस्तु, धन्यवादः। सम्यक् अस्ति महोदय। धन्यवादः। विवरणं तु तादृशं विवरणम् इदानीमेव शृणुमः वयम्। एतादृशविवरणं प्राप्नुमः। धन्यवादः। महोदय, भवान् तु योगशास्त्रविशेषज्ञः। भवतः विवरणं तदुद्देश्य एव योगेन क्रियते वा, अथवा तदेव अभिप्रायः अस्ति वेदे? अतः समीचीनः प्रश्नः महोदय। am I biased or kind of tuned towards only presenting योगशास्त्रार्थः इति चेत् अहं भाष्यमेव पठितवान्। स्वयं सायणाचार्यः यः वेदभाष्यकर्ता, सः स्वयं योगमुखेनैव विवृणोति इति ममापि आश्चर्यम्। अतः मम आश्चर्यं सन्तोषश्चापि। तर्हि नाम सर्वेपि मन्त्राः एवं योगपुरस्सरम् उच्यन्ते इति न। अयं मन्त्रः विशिष्य अत्र योग पुरस्सरं, यदा वयं सहना भवतु इति वयं शान्तिमन्त्रं यदा तस्य अर्थं चिन्तयामः तद् भिन्नमेव अस्ति।
परन्तु एवमपि एकं पत्रमपि अहं लिखन् अस्मि। वेदमन्त्राणां प्रतिपादने योगः कियत् प्रमाणेन सायणाचार्यैः स्वीकृतः इति विषयेपि अहम् एकं पत्रं रचयन् अस्मि। सो इन्फ्लुयेन्स् आफ् योगिक् ट्रेडिशन् आन् सायणाचार्य इन् प्रेसेण्टिङ्ग् द मीनिङ्ग्स् आफ् वेदिक् मन्त्रास् इत्यपि मया तत्र मम प्रयोजनं तेन प्राप्तम् अस्ति। परन्तु सर्वेषां मन्त्राणां योगपुरस्सरमेव विवरणम् इति न। भाष्ये यथा अस्ति तदहं प्रस्तौमि। मूलतः अहं वेदाध्यायी एव, वेदाध्ययनमेव कृतवान्, अतः वेदाध्यायी विशिष्य योगे अभिरुचिमान् इति वक्तुं शक्यते। धन्यवादः महोदय। अस्तु। सम्यक्। तथैव महोदयस्य शोधकार्यमस्ति पुराणेषु अपि योगस्य विषये बहुभिः शास्त्रैः सह योगस्य तत्र समन्वयं महोदय साधयति, सम्बन्धम् अपि प्रतिपादयति इति विशेषः एव। वयं तु धन्याः महोदय, एवं बहु किमपि ज्ञातव्यमस्ति। अत्र एकं वदामि यत् भवन्तः सर्वे शृण्वन्ति, सम्यक् अस्ति, परन्तु टिप्पणीमपि लिखन्तु, अस्माकं सर्वेषामपि उपकारकं भवति इति चिन्तयामि। समापयामः महोदय? हा। आं महोदय। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः महोदय।